श्री शिव पंचाक्षर स्तोत्रम नागेंद्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै न काराय नमः शिवाय मंदाकिनी सलील चन्दन चरचिताय नंदीश्वर प्रथमनाथ महेश्वराय मन्दार पुष्प बहुपुष्प सूपुचिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवद नापच्यवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमाय मुनीन्द्रदेवार्चितशेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै न काराय नमः शिवाय मन्दा मन्दार पुष्प बहुपुष्प बहुपुष्पसूपुचिताय तस्मै न काराय नमः शिवाय शिवाय गौरिवद नाम् वृन्द सूर्याय दक्षाभरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रथमनाथमहेश्वराय मन्दारपुष्प बहुपुष्पसूपुचिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवद नाम् च सूर्याय दक्षाभरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रथमनाथमहेश्वराय मन्दारपुष्प बहुपुष्पसुपुचिताय तस्मै न काराय नमः शिवाय शिवाय गौरीवद नाम् वृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रथमनाथमहेश्वराय मन्दारपुष्प बहुपुष्पसुपुचिताय तस्मै न काराय नमः शिवाय शिवाय गौरीवद नाब्ज्यवृन्द सूर्याय दक्षाभरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै वकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्राय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै न नमः शिवाय मंदाकिनी सलील चन्दन चरचिताय नन्दीश्वर प्रथमनाथ महेश्वराय मन्दार पुष्प बहुपुष्प सूपूजिताय तस्मै न नमः शिवाय शिवाय गौरीवद नाम् वृन्द सूर्याय दक्षाधरनाशकाय श्रीनीलकंठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्वांग महेश्वराय नित्याय शुद्धा दिगंबराय तस्म काराय नमः शिवाय मंदाकिसलचंदन चर्चिताय नंदीश्वर प्रथमनाथ महेश्वराय मंदार पुष्प बहुपुष्पूपुचिताय तस्म काराय नमः शिवाय शिवाय गौरीवद नाम् च वृन्द सूर्याय दक्षाधरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै न काराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रथमनाथमहेश्वराय मन्दारपुष्प बहुपुष्पसुपुचिताय तस्मै न काराय नमः शिवाय शिवाय गौरिवद नाम् वृन्द सूर्याय दक्षाद्वरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय सना दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिव सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय महेश्वराय नि शुद्धा दिगंबराय तस्म नकाराय नमः शिवाय मंदाकिसलचंदन चर्चिता नंदीश्वर प्रथमनाथ महेश्वराय मंदार पुष्प बहुपुष्पूपुचिताय तस्म मकाराय नमः शिवाय शिवाय गौरीवद नाम् वृन्द सूर्याय दक्षापरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य वैश्वा नरलोचनाय तस्मै काराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्वागा निय शुद्धा दिगंबराय तस्म काराय नमः शिवाय मंदाकिसलचंदन चर्चिता नंदीश्वर प्रथमनाथ महेश्वराय मंदार पुष्प बहुपुष्पूपुचिताय तस्म काराय नमः शिवाय शिवाय गौरीवद नाम् च वृन्द सूर्याय दक्षाधरनाशकाय श्रीनीलकण्ठाय ऋषध्वजाय तस्मै श्रीकाराय नमः शिवाय शेखराय मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रथमनाथमहेश्वराय मन्दारपुष्प बहुपुष्पसुपुचिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवद नाच्यवृन्द सूर्याय दक्षाभरनाशकाय श्रीनीलकण्ठाय ऋषध तस्मै श्रीकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय नरलोचनाय तस्मै वकाराय शिवाय यक्ष स्वरूपाय जटाधराय पीनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय पंचाक्षरमिदं पुण्यं यः पठेत्चि वसन्निव शिवलोकं वाप्नोति शिवेन सहमोदते इति श्री शिव शिवपंचाक्षर स्तोत्रम्